तदा वृन्दारण्ये विपुल यमुना तीरपुलिने चरन्तं गोविन्दं हलधर सुधामादिसहितम् अहो कृष्णस्वामिन् मधुर मुरली मोहन विभो प्रसीदेति क्रोशान् निमिषमिव नेष्यामि दिवसान् कदा कालिन्दीयैर्हरिचरणमुद्राङ्किततटैः स्मरन् गोपीनाथं कमलनयनं सस्मितमुखम् अहो पूर्णानन्दाम्बुजवदनभक्तैकललन प्रसीदेति क्रोशान्निमिषमिव नेष्यामि दिवसान् कदाचित्खिलन्तं व्रजपरिसरे गोपतनयैः कुतश्चित् सम्प्राप्तं किमपि लसितं गोपललनम् अये राधे किं वा हरसि रसिके कञ्चुकयुगम् प्रसीदेति क्रोशान्निमिषमिव नेष्यामि दिवसान् कदाचिद्गोपीनां हसितचकितस्निग्धनयनम् स्थितं गोपीवृन्दे नटमिव नटन्तं सुललितम् सुराधीशैः सर्वैस्तुतपदमिदं श्रीहरिमिति प्रसीदेति क्रोशान्निमिषमिव नेष्यामि दिवसान् कदाचित् सच्छायाश्रितमभिमहान्तं यदुपतिम् समाधिस्वच्छायाञ्चल इव विलोलैकमकरम् अये भक्तोदाराम्बुजवदननन्दस्य तनय प्रसीदेति क्रोशान्निमिषमिव नेष्यामि दिवसान् कदाचित्कालिन्द्यास्तटतरुकदम्बे स्थितममुं स्मयन्तं साकूतं हृतवसनगोपीसुतपदम् अहो शक्रानन्दाम्बुजवदनगोवर्धनधर प्रसीदेति क्रोशान्निमिषमिव नेष्यामि दिवसान् कदाचित्कान्तारे विजयसखमिष्टं नृपसुतं वदन्तं पार्थेति नृपसुतसखे बन्धुरिति च भ्रमन्तं विश्रान्तं श्रितमुरलिमास्यं हरिममी प्रसीदेति क्रोशान्निमिषमिव नेष्यामि दिवसान् कदा द्रक्ष्ये पूर्णं पुरुषममलं पङ्कजदृशम् अहो विष्णो योगीन्द्रसिकमुरलीमोहन विभो दयां कर्तुं दीने परमकरुणाब्धे समुचितम् प्रसीदेति क्रोशान्निमिषमिव नेष्यामि दिवसान्।